अथ आसीन शुक्ल एकादशी पापांकुशा एकादशी व्रत कथा। युधिष्ठिर उवाच कथयस्व प्रसादेन भगवन् मधुसूदन ईशस्य शुक्लपक्षे तु किं नामैकादशी भवेत्। श्रीकृष्ण उवाच श्रीणुराजेन्द्र वक्ष्यामि माहात्म्यं पापनाशनम्। शुक्लपक्षे चाश्वयुजे भवेदेकादशी तुया पापांकुशेति विख्याता सर्वपापहरा परा। पद्मनाभाभिधानं तु पूजये तत्र मानवः। सर्वाभीष्टफलप्राप्त्यै स्वर्गमोक्षप्रदं नृणां तपस् तप्त्वा नरस्तीव्रं चिरं सुनियते द्र्यः। यत्फलं समवाप्नोति तं नत्वा गरुडध्वजं कृत्वापि बहुशः पापं नरो मोहसमन्वितः। नयाति नरकं घोरं नत्वा पापहरं हरिं। पृथिव्यां यानि तीर्थानि पुण्यान्यायतनानि च तानि सर्वाण्यवाप्नोति विष्णुर्नामानुकीर्तनात्। देवं स्रांगधरं विष्णुं ये प्रपन्ना जनार्दनम्। न तेषां यमलोकश्च नृणां वै जायते क्वचिद्। उपोष्यैकादशीमेकां प्रसङ्गेनापि मानवाः। नयान्ति यातनां याम्यां पापं कृत्वा तिदारुणं। वैश्रव पुरुषो भूत्वा शिवनिन्दां करोति यः। यो निन्देद् वैश्रवं लोकं स याति नरकं ध्रुवम्। अश्वमेधसहस्राणि राजसूयशतानि च। एकादश्योपवासस्य कलां नार्हन्ति षोडशीम्। एकादशी समं पुण्यं किञ्चिल्लोके न विद्यते। नेदृशं पावनं किञ्चिद् त्रिषु लोकेषु विद्यते। यादृशं पद्मनाभस्य दिनं पातकनाशनम्। यावन्नोपोष्यते जन्तु पद्मनाभदिनं शुभम्। तावत् पापानि देहेऽस्मि तिष्ठन्ति मनुजाधिप। नैकादशी समं किञ्चित् त्रिषु लोकेषु विद्यते। व्याजिनापि कृता राजन् न दर्शयति भास्करीम्। स्वर्गमोक्षप्रदाहे सा शरीरारोग्यदायिनी। सुकलत्र प्रदाहे सा धनधान्यप्रदायिनी। न गङ्गा न गया राजन् न काशी न च पुष्करम्। न चापि कौरवं क्षेत्रं पुण्यं भूपहरेर्दिनात्। रात्रौ जागरणं कृत्वा समुपोष्य हरेर्दिनम्। अनायासेन भूपाल प्राप्यते वैष्णवं पदम्। दश वै मातृपक्षे च दश राजेन्द्रपैतृके। प्रियाया दशपक्षे तु
पुरुषानुद्धरेन्नरः चतुर्भुजा दिव्यरूपा नागारिकृतकेतनाः श्रग्विडः पीतवस्त्राश्च प्रयान्ति हरिमन्दिरम् बालत्वे यौवनत्वे च वृद्धत्वेऽपि नृपोत्तम उपस्येकादशीं नूनं नैति पापोऽपि दुर्गतिं पापाङ्कुशामुपोस्यैव आसिने चासितेतरे सर्वपापविनिर्मुक्तो हरिलोकं स गच्छति दत्त्वा हेमतिलान् भूमिं गामन्नब्मुदकं तथा उपानद्वस्त्रछत्रादि न पश्यति यमं नरः अवन्ध्यं दिवसं कुर्याद् दरिद्रोऽपि नृपोत्तमः समाचरन् यथा शक्ति स्नानदानादिका क्रियाः तडागारामसौधानां सतराणां पुण्यकर्मणां कर्तारो नैव पश्यन्ति धीरास्तां यमयातनां दीर्घायुषो धनाढ्यांश्च कुलीनारोगवर्जिताः दृश्यन्ते मानवालोके पुण्यकर्तार ईदृशाः किमतरः बहुनोक्तेन यान्त्यधर्मेण दुर्गतिम् आरोहन्ति दिवं धर्मे नात्र कार्याविचारणा इति ते कथितं राजन् यत्पृष्टोऽहं त्वया नघ तस्मात् सर्वै प्रकर्तव्य मेतद् पापाङ्कुशाव्रतम् इति ते कथितं राजन् यत्पृष्टोऽहं त्वया नघ तस्मात् सर्वै प्रकर्तव्य मेतद् पापाङ्कुशाव्रतम् इति ते कथितं राजन् यत्पृष्टोऽहं त्वया नघ तस्मात् सर्वै प्रकर्तव्यम् एतत् पापाङ्कुशाव्रतम् जय जय श्री भविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे आश्विनशुक्लैकादशी पापाङ्कुशा एकादशी माहात्म्यं सम्पूर्णम् ॐ सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ श्रीलक्ष्मीनारायणाभ्यां नमो नमः।